नमो नमः। अष्टमकक्ष्यायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं चतुर्थं पाठं पठामः। पाठस्य नाम सदैव पुरतो निधेहि चरणम् इति। सदैव पुरतो निधेहि चरणम् इति गीतं राष्ट्रवादिकविना श्रीधरभास्करवर्णेकरेण विरचितमस्ति। जीवने अनेकाः समस्याः भवन्ति। धैर्येण आत्मविश्वासेन च तासां समाधानं कृत्वा सर्वदा अग्रे गन्तुम् इदं गीतं प्रेरयति। अनेन गीतेन कविना जनजागरणस्य कर्मठतायाः च सन्देशः प्रदत्तः अस्ति। पाठे विशिष्टमस्ति यत् इदं प्रेरणागीतम्। अत एव गीते लोट्लकारस्य विधिलिङ्लकारस्य च प्रयोगः अस्ति। यतोहि अनयोः लकारयोः प्रयोगः प्रेरणार्थे भवति। अधुना गीतं शृण्मः। चतुर्थः पाठः सदैव पुरतो निधेहि चरणम्। चल पुरतो निधेहि चरणं, सदैव पुरतो निधेहि चरणं। चल चल पुरतो निधेहि चरणं, सदैव पुरतो निधेहि चरणं। चल चल पुरतो निधेहि चरणं, सदैव पुरतो निधेहि चरणं। चल चल पुरतो निधेहि चरणं, सदैव पुरतो निधेहि चरणं। विषमः प्रखरा हिंस्रापशवः परितो घोरः। अतिपाषाणा विषमः प्रखरा हिंस्रापशवः परितो घोरा। सुदुष्करं खलु यद्यपि गमनं, सदैव पुरतो निधेहि चरणं। चल चल पुरतो निधेहि चरणम्।
चल पुरतो चल चल पुरतो चल चल पुरतो निधेहि चरणम्। अधुना गीतस्य विवरणं कुर्मः। प्रथमं पद्यं पश्यन्तु। चल चल पुरतो निधेहि चरणं सदैव पुरतो निधेहि चरणं चल चल पुरतो निधेहि चरणं सदैव पुरतो निधेहि चरणम्। गिरिशिखरे ननु निजनिकेतनं विनैव यानं नगारोहणं बलं स्वकीयं भवति साधनं सदैव पुरतो निधेहि चरणं चल चल पुरतो निधेहि चरणम्। इदानीम् अस्य पदच्छेदं पश्यामः। चल चल पुरतः निधेहि चरणं सदा एव पुरतः निधेहि चरणं गिरिशिखरे ननु निजनिकेतनं विना एव यानं नगारोहणं बलं स्वकीयं भवति साधनं सदा एव पुरतः निधेहि चरणम्। अधुना अन्वयं पश्यन्तु। चल चल पुरतः चरणं निधेहि सदा पुरतः एव चरणं निधेहि। ननु गिरिशिखरे निजनिकेतनमस्ति, यानं विना एव नगारोहणं करणीयमस्ति, स्वकीयं बलं साधनम् एव भवति, अतः सदैव पुरतः चरणं निधेहि। अधुना अस्य शब्दार्थान् पश्यन्तु। चल इत्यत्र चल इति क्रियापदे चल इति धातुः लोट् लकारः मध्यमपुरुषः एकवचनम् अस्ति। गच्छ इत्यर्थः पुरतः इति अव्ययपदम् अर्थात् अग्रे इत्यर्थः। निधेहि इति क्रियापदं नि उपसर्गपूर्वकस्य धा इति धातोः लोट् लकारस्य मध्यमपुरुषस्य एकवचनस्य रूपं वर्तते। स्थापय इत्यर्थः। चरणम् इत्यत्र चरण इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। पादम् इत्यर्थः। सदैव इत्यत्र सदा एव इति विच्छेदः। एतत् अव्ययपदं सर्वदा इत्यर्थं बोधयति। गिरिशिखरे इत्यत्र गिरिशिखर इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् पर्वतस्य शीर्षभागे। ननु इति अव्ययपदम् अस्ति, अर्थात् निश्चयेन। निजनिकेतनम् इत्यत्र निजनिकेतन इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् स्वीयः निवासः इत्यर्थः। यानम् इत्यत्र यान इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् वाहनम् इत्यर्थः। विना इति अव्ययपदम् अस्ति, अभावः इत्यर्थः। नगारोहणम् इत्यत्र नग आरोहणम् इति विच्छेदः। अत्र
नगारोहण इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् पर्वतस्य आरोहणम् इत्यर्थः। स्वकीयम् इत्यत्र स्वकीय इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् स्वस्य इति। बलम् इत्यत्र बल इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, शक्तिः इत्यर्थः। साधनम् इत्यत्र साधन इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् सहायकम्। भवति इत्यत्र भूधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, वर्तते इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। निधेहि अर्थात् स्थापनीयम्। किं स्थापनीयम्? चरणं स्थापनीयम्। चरणं कुत्र स्थापनीयम्? चरणं पुरतः अर्थात् अग्रे स्थापनीयम्। कदा पुरतः चरणं स्थापनीयम्? सदा पुरतः चरणं स्थापनीयम्। अस्ति किमस्ति? निजनिकेतनम् अस्ति। निजनिकेतनं कुत्र अस्ति? निजनिकेतनं गिरिशिखरे अस्ति। निजनिकेतनं गन्तुं किं करणीयम्? निजनिकेतनं गन्तुं नगारोहणं करणीयम्। नगारोहणं कथं करणीयम्? यानं विना एव नगारोहणं करणीयम्। भवति किं भवति? बलं भवति। बलं किं भवति? बलं साधनं भवति। कीदृशं बलं साधनं भवति? स्वीयं बलं साधनं भवति। इदानीम् अस्य भावार्थं पश्यामः। अस्माभिः निरन्तरं चलनीयम् एव, अग्रे अग्रे गन्तव्यम्। यदि अस्माकं गृहं गिरिशिखरे अपि भवेत्, तथापि यानादि साधनानि विना एव शिखराणि प्रति गन्तव्यम्। अस्माकं तादृशं बलं भवेत्। अधुना हिन्द्यां भावं जानीमः। चलो चलो, आगे कदम बढ़ाते चलो। हमेशा आगे कदम बढ़ाते चलो। निश्चित ही अपना घर पर्वत की चोटी पर है। साधन के बिना ही पर्वत पर चढ़ना है। आत्मविश्वास से आगे बढ़ोगे तो निश्चित ही लक्ष्य प्राप्त होगा, क्योंकि स्वयं की शक्ति ही आगे बढ़ने में सहायक होती है। इसलिए सदा आगे कदम बढ़ाते चलो। अधुना अग्रिमं पद्यं पश्यामः। पथि पाषाणा विषमः प्रखरा, हिंस्रा पशवः परितो घोरा। सुदुष्करं खलु यद्यपि गमनं, सदैव पुरतो निधेहि चरणम्। चल चल पुरतो निधेहि चरणम्। आदौ अस्य पदच्छेदं पश्यन्तु। पथि पाषाणाः विषमाः प्रखराः हिंस्राः पशवः परितः घोराः। सुदुष्करं खलु यदि अपि गमनं सदा एव पुरतः निधेहि चरणम्। इदानीम् अस्य अन्वयं पश्यामः। पथि विषमाः प्रखराः
पाषाणाः सन्ति। परितः घोराः हिंस्राः पशवः सन्ति। यद्यपि गमनं सुदुष्करं खलु, तथापि सदैव पुरतः चरणं निधेहि। अधुना शब्दार्थान् पश्यामः। पथि इत्यत्र पथिन् इति नकारान्त पुल्लिङ्गशब्दः। सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् मार्गे। विषमाः इत्यत्र विषम इति अकारान्त पुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् असामान्याः। प्रखराः इत्यत्र प्रखर इति अकारान्त पुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् तीक्ष्णाः। पाषाणाः इत्यत्र पाषाण इति अकारान्त पुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् अस्माः अथवा प्रस्तराणि। अत्र विषमाः प्रखराः इति पदद्वयम् अपि पाषाणाः इति पदस्य विशेषणम् अस्ति। पाषाणाः इति पदं विशेष्यम् अस्ति। परितः इति अव्ययपदम् अस्ति, अर्थात् चतस्रिषु दिक्षु। घोराः इत्यत्र घोर इति अकारान्त पुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् भयङ्कराः। हिंस्राः इत्यत्र हिंस्र इति अकारान्त पुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् हिंसकाः। पशवः इत्यत्र पशु इति उकारान्त पुल्लिङ्गशब्दः। प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् वन्यप्राणिनः। अत्र हिंस्राः घोराः इति पदद्वयं पशवः इत्यस्य पदस्य विशेषणम् अस्ति। पशवः इति च विशेष्यं वर्तते। यद्यपि इत्यत्र यदि अपि इति विच्छेदः। एतत् स्वीकारार्थबोधकम् अव्ययपदम् अस्ति। एतत् सत्यं यत् इति भावार्थः। गमनम् इत्यत्र गमन इति अकारान्त नपुंसकलिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति, चलनम् इत्यर्थः। सुदुष्करम् इत्यत्र सुदुष्कर इति अकारान्त नपुंसकलिङ्गशब्दः। प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अति कठिनम् खलु इति अव्ययपदम् अस्ति। निश्चयेन इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन श्लोकस्य भावार्थं जानीमः। सन्ति के सन्ति? पाषाणाः सन्ति। कीदृशाः पाषाणाः सन्ति? विषमाः पाषाणाः सन्ति। पुनः कीदृशाः विषमाः पाषाणाः सन्ति? प्रखराः विषमाः पाषाणाः सन्ति। कुत्र प्रखराः विषमाः पाषाणाः सन्ति? पथि अर्थात् मार्गे प्रखराः विषमाः पाषाणाः सन्ति। पुनः च पथि के सन्ति? पथि पशवः सन्ति। पथि कीदृशाः पशवः सन्ति? पथि हिंस्राः पशवः सन्ति। पुनः कीदृशाः हिंस्राः पशवः सन्ति? घोराः
हिंस्राः पशवः सन्ति? कुत्र घोराः हिंस्राः पशवः सन्ति? परितः घोराः हिंस्राः पशवः सन्ति। गमनं कीदृशमस्ति? गमनं सुदुष्करमस्ति। इदानीम् अस्य भावार्थं पश्यामः। मार्गे असामान्याः तीक्ष्णाः पाषाणाः हिंसकाः पशवः च सन्ति। अतः मार्गः अति कठिनः। तथापि अस्माभिः निरन्तरम् अग्रे अग्रे गन्तव्यम्। अधुना हिंदी भावार्थं पश्यन्तु। हमारे मार्ग में असामान्य नुकीले पत्थर और भयंकर वन्य जीव हैं। माना कि वहां पहुंचना अत्यंत कठिन है, तथापि हमें सदा आगे कदम बढ़ाते रहना है। इदानीं अग्रिमं पद्यं पश्यामः। जहि भीतिं भज भज शक्तिं विधेहि राष्ट्रे तथानुरक्तिं कुरु कुरु सततं ध्येयस्मरणं सदैव पुरतो निधेहि चरणं चल चल पुरतो चल चल पुरतो चल चल पुरतो निधेहि चरणम्। अधुना पदच्छेदं पश्यन्तु। जहीहि भीतिं भज भज शक्तिं विधेहि राष्ट्रे तथा अनुरक्तिं कुरु कुरु सततं ध्येयस्मरणं सदा एव पुरतः निधेहि चरणम्। अधुना अन्वयं पश्यामः। त्वं भीतिं जहीहि शक्तिं भज भज तथा राष्ट्रे अनुरक्तिं विधेहि सततं ध्येयस्मरणं कुरु कुरु सदैव पुरतः चरणं निधेहि। इदानीम् अस्य शब्दार्थान् जानीमः। भीतिम् इत्यत्र भीति इति इकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। भयम् इत्यर्थः। जहीहि इति क्रियापदम्। अत्र हन् इति धातुः लोट् लकारः मध्यमपुरुषः एकवचनं वर्तते। मारय इत्यर्थः। भज इति क्रियापदे भज इति धातुः लोट् लकारः मध्यमपुरुषः एकवचनम् अस्ति। स्मर इत्यर्थः। तथा इति अव्ययपदम्। अत्र निश्चयार्थं निर्देशनार्थं च बोधयति। राष्ट्रे इत्यत्र राष्ट्र इति अकारान्त नपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् देशे। अनुरक्तिम् इत्यत्र अनुरक्ति इति इकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् अनुरागम् अथवा श्रद्धाम्। विधेहि इति क्रियापदम् वि उपसर्गपूर्वकस्य धा इति धातोः लोट् लकारस्य मध्यमपुरुषस्य एकवचनस्य रूपम् अस्ति। स्थापय इत्यर्थः। सततम् इति अव्ययपदम् अस्ति, अर्थात् निरन्तरम्। ध्येयस्मरणम् इत्यत्र ध्येयस्मरण इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति,
अर्थात कर्तव्यस्मरणं। कुरु इति क्रियापदे क्री धातुः लोट् लकारः मध्यमपुरुषः एकवचनम् अस्ति, अर्थात कर्तव्यं, करो इति इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावार्थं जानीमः। जहिहि अर्थात हन्तव्या। का हन्तव्या? भीतिः हन्तव्या। भीतिं हत्वा किं करणीयं? भीतिं हत्वा भजनीया। भीतिं हत्वा का भजनीया? भीतिं हत्वा शक्तिः भजनीया। विधेहि अर्थात करणीया। का करणीया? अनुरक्तिः करणीया। कुत्र अनुरक्तिः करणीया? राष्ट्रे अनुरक्तिः करणीया। कुरु अर्थात करणीयम्। किं करणीयम्? ध्येयस्मरणं करणीयम्। ध्येयस्मरणं कथं करणीयम्? सततं ध्येयस्मरणं करणीयम्। इदानीम् अस्य भावार्थं पश्यामः। सदैव भयं परित्यज्य शक्तेः स्मरणं कर्तव्यम्। देशं प्रति अनुरागं च प्रदर्शनीयम्। प्रतिदिनं निजकर्तव्यस्य स्मरणं कृत्वा निरन्तरम् अग्रे अग्रे गन्तव्यम्। अधुना हिंदी भावार्थं पश्यन्तु। हमें भय को छोड़कर अपने बल का स्मरण करना चाहिए। देश के प्रति प्रेम प्रदर्शित करना चाहिए। सदा अपने कर्तव्य का स्मरण करते हुए हमेशा आगे बढ़ते रहना है। मित्राणि, एतावता अस्माभिः चतुर्थः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।